अथ श्री दुर्गास्तवम् शत्रुपराजयाय अर्जुनकृतं महाभारतान्तर्गतं दुर्गास्तोत्रं विनियोगः। ॐ अस्य श्री भगवती दुर्गास्तोत्रमन्त्रस्य श्रीकृष्णार्जुनस्वरूपी नरनारायणो ऋषिः अनुष्टुप् छन्दः। श्री दुर्गा देवता ह्रीं बीजम् ऐं शक्तिः श्रीं कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ऋष्यादिन्यास श्रीकृष्णार्जुनस्वरूपी नरनारायणो ऋषिभ्यो नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री दुर्गा देवतायै नमः। हृदि ह्रीं बीजाय नमः। गुह्ये ऐं शक्त्यै नमः। पादयोः श्रीं कीलकाय नमः। नाभौ ममाभीष्टसिद्ध्यर्थे जपे विनियोगाय नमः। सर्वांगे करन्यास ॐ ह्रां अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां स्वाहा। ॐ ह्रूं मध्यमाभ्यां वषट्। ॐ ह्रैं अनामिकाभ्यां हुं। ॐ ह्रौं कनिष्ठिकाभ्यां वौषट्। ॐ ह्रः करतलकरपृष्ठाभ्यां फट्। अंगन्यास ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ ह्रूं शिखायै वषट्। ॐ ह्रैं कवचाय हुं। ॐ ह्रौं नेत्रत्रयाय वौषट्। ॐ ह्रः अस्त्राय फट्। ध्यानम् सिंहस्था शशिशेखरामरकतप्रख्या चतुर्भिर्भुजैः शङ्खं चक्रधनुश्शरांश्च दधतीं नेत्रैस्त्रिभिः शोभिताम्। आमुक्ताङ्गदहारकङ्कणरणत्काञ्चीक्वणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला। मानसपूजा। ॐ ह्रीं दुं दुर्गायै नमः। लं पृथिव्यात्मकं गन्धं समर्पयामि। ॐ ह्रीं दुं दुर्गायै नमः। हम् आकाशात्मकं पुष्पं समर्पयामि। ॐ ह्रीं दुं दुर्गायै नमः। यं वायुवात्मकं धूपम् आघ्रापयामि। ॐ ह्रीं दुं दुर्गायै नमः। रं वह्न्यात्मकं दीपं दर्शयामि। ॐ ह्रीं दुं दुर्गायै नमः। बम् अमृतात्मकं नैवेद्यं निवेदयामि। ॐ ह्रीं दुं दुर्गायै नमः। सं सर्वात्मकं ताम्बूलादि सर्वोपचारान् समर्पयामि। श्रीमहाभारते भीष्मपर्वान्तर्गते श्रीमद्भगवद्गीतापर्वणि त्रयोविंशोऽध्यायः। संजय उवाच धार्तराष्ट्रबलं दृष्ट्वा युद्धाय समुपस्थितम् अर्जुनस्य हितार्थाय कृष्णो वचनमब्रवीत्। श्रीभगवानुवाच शुचिर्भूत्वा महाबाहो सङ्ग्रामाभिमुखे स्थितः पराजयाय शत्रूणां दुर्गास्तोत्रमुदीरय। संजय उवाच
एवमुक्तोऽर्जुनः संख्ये वासुदेवेन धीमता अवतीर्य रथात् पार्थः स्तोत्रमाह कृताञ्जलिः। अथ दुर्गादेवी स्तवम्। श्री अर्जुन उवाच नमस्ते सिद्धसेनानि आर्ये मन्दरवासिनी कुमारी कालिकापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तुते चण्डी चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनि महाभागे कराली विजये जये शिखिपिच्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषाश्रिक्प्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये उमे शाकम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षि विरूपाक्षि सुधूम्राक्षि नमोऽस्तुते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसे जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादादरणाजिरे कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां संख्ये वीक्षसे सिद्धचारणैः फलश्रुतिः य इदं पठते स्तोत्रं कल्य उत्थाय मानवः यक्षरक्षः पिशाचेभ्यो न भयं विद्यते सदा न चापि रिपवस्तेभ्यः सर्पाद्या ये च दंष्ट्रिणः न भयं विद्यते तस्य सदा राजकुलादपि विवादे जयमाप्नोति बद्धो मुच्येत बन्धनात् दुर्गं तरति चावश्यं तथा चोरैर्विमुच्यते संग्रामे विजयेन्नित्यं लक्ष्मीं प्राप्नोति केवलाम्
आरोग्यबलसम्पन्नो जीवेद् वर्षशतं तथा। एतद्दृष्टं प्रसादात्तु मया व्यासस्य धीमतः यत्र धर्मो द्युतिः कान्तिर्यत्र ह्रीः श्रीस्तथा मतिः यतो धर्मस्ततः कृष्णो यतः कृष्णस्ततो जयः। इति श्रीमन्महाभारते भीष्मपर्वणि श्रीमद्भगवद्गीतापर्वणि दुर्गास्तोत्रे त्रयोविंशोऽध्यायः।